ॐ श्रौत्रार्हन्ति जणैरुण्यैर्महर्षिभिर्हृदिमन्तोष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षष्ठः पाठः गतपाठः प्रवृत्तः। अस्मिन् षष्ठे पाठे तत्र आदौ तावत् कुट्टच्छेदनभर्त्सनयोः इति धातुः पठितः। अयं धातुः पूर्णार्थकोऽपि भवति इति केचन कथयन्ति। ततः पुट्टचुट्ट अल्पीभावे इति धातुः पठितः। ततः अट्टशुट्ट अनादरे इति पठितः। ततः लुण्ठस्तेये इति धातुः पठितः। ततः शठ श्वठ असंस्कारगत्योः इति एतद्धातुद्वयं च पठितं। ततः श्वठी इत्येके इति अपि अस्य धातोः विषये तत्र उक्तं। नाम श्वठ इति तु दृश्यते एव, परन्तु श्वठी इत्यपि दृश्यते इत्युक्तं। श्वठी इति धातोः तत्र रूपाणि अस्माभिः उच्यमानानि आसन्। अस्मिन् पाठे वक्तव्यानि सन्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः लक्षिताः। अपि पृथद् इति णिचमाश्रित्य प्राप्तं गुणं बाधित्वा ऋकारे द्वित्वे इरदत्वे हलादिशेषे सन्वत्वादित्वे दीर्घे रूपम् इति भावः। अपपर्थदिति ऋत्वाभावपक्षे द्विर्वचने चीति निषेधात् गुणात् प्राग् द्वित्वे उरदत्वे हलादिशेषे ऋकारस्य णिचमाश्रित्य गुणेरपरत्वे अपपर्थत् इत्यत्र लघुपरकत्वाभावेन सन्वत्वविरहात् इत्वदीर्घौ नेति भावः इति एतावत्पर्यन्तः च विषयः अस्माभिः गते पाठे पठितः। व्याख्याभागः अपि एतावत्पर्यन्तः दृष्टः। ततः तदेव नाम गतपाठस्य अन्ते शम्ब इति मतभेदेन यः धातुः अस्ति, शम्ब इति न श्वठी इति मतभेदेन यः धातुः अस्ति, सः धातुः अस्माभिः पठ्यमानः वर्तते। तस्य लृट् लकारान्तानि रूपाणि अस्माभिः उक्तानि। अधुना तावत् लोट् लकारादारभ्य अस्माभिः अत्र रूपाणि वक्तव्यानि सन्ति श्वठी इत्येतस्य। एतावान् विषयः गते पाठे पठितः। अयं षष्ठः पाठः अस्माकं क्रमे सम्पन्नः। अधुना तावत् चुरादिप्रकरणस्यास्य अस्माकं क्रमे सप्तमः पाठः आरब्धो भवति। सप्तमे अस्मिन् पाठे श्वठी इति धातोः लोट आरभ्यरूपाणि वक्तव्यानि सन्ति। तत्र लोटि परस्मैपदे श्वण्ठयतु श्वण्ठयत्तात् श्वण्ठयत्तां श्वण्ठयन्तु, श्वण्ठय श्वण्ठयत्तात् श्वण्ठयतं श्वण्ठयत, श्वण्ठयानि श्वण्ठयाव श्वण्ठयाम। आत्मनेपदपक्षे श्वण्ठयतां श्वण्ठयेतां श्वण्ठयन्तां, श्वण्ठयस्व श्वण्ठयेथां श्वण्ठयध्वं, श्वण्ठयै श्वण्ठयावहै श्वण्ठयामहै। ततः लङि परस्मैपदपक्षे अश्वण्ठयत् अश्वण्ठयताम् अश्वण्ठयन्, अश्वण्ठयः अश्वण्ठयतम् अश्वण्ठयत, अश्वण्ठयम् अश्वण्ठयाव अश्वण्ठयाम। आत्मनेपदपक्षे अश्वण्ठयत अश्वण्ठयेताम् अश्वण्ठयन्त,
अश्वण्ठयथाः अश्वण्ठयेथाम् अश्वण्ठयध्वम् अश्वण्ठये अश्वण्ठयावहि अश्वण्ठयामहि इति इमानि रूपाणि भवन्ति। ततः विधिलिङ्गः परस्मैपदपक्षे श्वण्ठयेत् श्वण्ठयेतां श्वण्ठयेयुः श्वण्ठयेः श्वण्ठयेतां श्वण्ठयेतं श्वण्ठयेत श्वण्ठयेयं श्वण्ठयेव श्वण्ठयेम। आत्मनेपदपक्षे श्वण्ठयेत श्वण्ठयेयातां श्वण्ठयेरन् श्वण्ठयेथाः श्वण्ठयेयाथां श्वण्ठयेध्वम् श्वण्ठयेय श्वण्ठयेवहि श्वण्ठयेमहि। ततः आशीर्लिङ्गे परस्मैपदपक्षे श्वण्ठ्यात् श्वण्ठ्यास्तां श्वण्ठ्यासुः श्वण्ठ्याः श्वण्ठ्यास्तं श्वण्ठ्यास्त श्वण्ठ्यासं श्वण्ठ्यास्व श्वण्ठ्यास्म। आत्मनेपदपक्षे श्वण्ठैषीष्ट श्वण्ठैषीयास्तां श्वण्ठैषीरन् श्वण्ठैषीष्ठाः श्वण्ठैषीयास्थां श्वण्ठैषीढ्वम् श्वण्ठैषीय श्वण्ठयीषीय श्वण्ठयीषीवहि श्वण्ठयीषीमहि। लुङि परस्मैपदपक्षे अशश्वण्ठत् अशश्वण्ठताम् अशश्वण्ठन् अशश्वण्ठः अशश्वण्ठतम् अशश्वण्ठत अशश्वण्ठम् अशश्वण्ठाव अशश्वण्ठाम। आत्मनेपदपक्षे अशश्वण्ठत अशश्वण्ठेताम् अशश्वण्ठन्ताम् अशश्वण्ठथाः अशश्वण्ठेथाम् अशश्वण्ठध्वम् अशश्वण्ठे अशश्वण्ठावहि अशश्वण्ठामहि। आशीर्लिङ्गे परस्मैपदपक्षे अश्वण्ठयिष्यत् अश्वण्ठयिष्येताम् अश्वण्ठयिष्यताम् अश्वण्ठयिष्यन् अश्वण्ठयिष्यः अश्वण्ठयिष्येत्थाम् अश्वण्ठयिष्यध्वम् अश्वण्ठयिष्ये अश्वण्ठयिष्यावहि अश्वण्ठयिष्यामहि। क्षन्तव्य अश्वण्ठयिष्यम् अश्वण्ठयिष्याव अश्वण्ठयिष्यामः परस्मैपदरूपाणि किल। आत्मनेपदपक्षे अश्वण्ठयिष्यत अश्वण्ठयिष्येताम् अश्वण्ठयिष्यन्ताम् अश्वण्ठयिष्यथाः अश्वण्ठयिष्येथाम् अश्वण्ठयिष्यध्वम् अश्वण्ठयिष्ये अश्वण्ठयिष्यावहि अश्वण्ठयिष्यामहि इति इमानि रूपाणि भवन्ति। मतभेदेन अयं धातुः। इदानीम् अग्रे के धातवः मूले सन्ति इति अपि पश्यामः। तत्र तुजिपिजि हिंसा बलादाननिकेतनेषु एते तत्र भवन्ति धातवः। अपि च अत्र श्वठि इति धातुः इदित् अस्ति खलु। इदित्करणञ्च णिचः पाक्षिकत्वे लिङ्गम् इति पूर्वमुक्तं खलु। अतः पक्षे प्रकृते श्वण्ठति श्वण्ठतः श्वण्ठन्ति श्वण्ठसि श्वण्ठथः श्वण्ठतः श्वण्ठामि श्वण्ठावः श्वण्ठामः इति लिटि शश्वण्ठ शश्वण्ठत्तुः शश्वण्ठुः शश्वण्ठिथ शश्वण्ठथुः शश्वण्ठ शश्वण्ठ शश्वण्ठिव शश्वण्ठिम इति लिटि रूपाणि भवन्ति। लुटि श्वण्ठिता श्वण्ठितारौ श्वण्ठितारः श्वण्ठितासि श्वण्ठितास्थः श्वण्ठितास्थ श्वण्ठितास्मि श्वण्ठितास्वः श्वण्ठितास्मः। लुटि श्वण्ठतु श्वण्ठतात् श्वण्ठतां श्वण्ठन्तु श्वण्ठ श्वण्ठतात् श्वण्ठतं श्वण्ठत श्वण्ठानि श्वण्ठाव श्वण्ठाम। लृटि श्वण्ठिष्यति श्वण्ठिष्यतः श्वण्ठिष्यन्ति श्वण्ठिष्यसि श्वण्ठिष्यत्थः श्वण्ठिष्यथ श्वण्ठिष्यामि श्वण्ठिष्यावः श्वण्ठिष्यामः। लोटि नैव पूर्वमय लुटः उक्तानि लुटः स्थाने लोटः उक्तानि। लोट् तु वस्तुतः लृटः अनन्तरं खलु वक्तव्यः। अस्तु तर्हि इदानीं लुटः वदामि। श्वण्ठिता श्वण्ठितारौ श्वण्ठितारः श्वण्ठितासि श्वण्ठितास्थः श्वण्ठितास्थ श्वण्ठितास्मि श्वण्ठितास्वः श्वण्ठितास्मः। ततः लङि अश्वण्ठत् अश्वण्ठताम् अश्वण्ठन् अश्वण्ठः अश्वण्ठतम् अश्वण्ठत अश्वण्ठम् अश्वण्ठाव अश्वण्ठाम। विधिलिङ्गे श्वण्ठेत् श्वण्ठेतां श्वण्ठेयुः श्वण्ठेः श्वण्ठेतं श्वण्ठेत श्वण्ठेयं श्वण्ठेव श्वण्ठेम।
आशीर्लिङ्गे शुण्ठ्यात् शुण्ठ्यास्तां शुण्ठ्यासुः शुण्ठ्याः शुण्ठ्यास्तं शुण्ठ्यास्त शुण्ठ्यासं शुण्ठ्यास्व शुण्ठ्यास्म। लुङि अश्वण्ठीत अश्वण्ठिष्टाम् अश्वण्ठिषुः अश्वण्ठीः अश्वण्ठिष्टम् अश्वण्ठिष्ट अश्वण्ठिषम् अश्वण्ठिष्व अश्वण्ठिष्म। लृङि अश्वण्ठिष्यत् अश्वण्ठिष्यताम् अश्वण्ठिष्यन् अश्वण्ठिष्यः अश्वण्ठिष्यतम् अश्वण्ठिष्यत अश्वण्ठिष्यम् अश्वण्ठिष्याव अश्वण्ठिष्याम इति इमानि रूपाणि भवन्ति। ततः अग्रिमः धातुः भवति तुजि इति। अर्थः पठितः अस्माभिः। हिंसाबलादाननिकेतनेषु। हिंसा ज्ञायते, बलं द्वितीयः अर्थः। अन्यच्च आदानं नाम ग्रहणं, निकेतनं नाम निवासः इति अर्थाः भवन्ति। एतेषु अर्थेषु एतद्धातुद्वयं भवति। इदित् वर्तते एतद्धातुद्वयमपि। इदित्करणञ्च प्रकृते अपि तत्र तन्नाम णिचः पाक्षिकत्वे लिङ्गं मन्तव्यम्। अस्तु, आदौ णिचपक्षे एव रूपाणि वदामः। तत्रापि परस्मैपदपक्षे तुञ्जयति तुञ्जयतः तुञ्जयन्ति तुञ्जयसि तुञ्जयथः तुञ्जयथः तुञ्जयामि तुञ्जयावः तुञ्जयामः। आत्मनेपदपक्षे तुञ्जयते तुञ्जयेते तुञ्जयन्ते तुञ्जयसे तुञ्जयेथे तुञ्जयध्वे तुञ्जये तुञ्जयावहे तुञ्जयामहे। लिटि परस्मैपदपक्षे तुञ्जयाञ्चकार तुञ्जयाञ्चक्रतुः तुञ्जयाञ्चक्रुः तुञ्जयाञ्चकर्थ तुञ्जयाञ्चक्रतुः तुञ्जयाञ्चक्र तुञ्जयाञ्चकार तुञ्जयाञ्चक्र तुञ्जयाञ्चकृव तुञ्जयाञ्चकृम। आत्मनेपदपक्षे तुञ्जयाञ्चक्रे तुञ्जयाञ्चक्राते तुञ्जयाञ्चक्रिरे एवं तुञ्जयाञ्चक्रिरे तुञ्जयाञ्चकृषे तुञ्जयाञ्चक्राथे तुञ्जयाञ्चकृढ्वे तुञ्जयाञ्चक्रे तुञ्जयाञ्चकृवहे तुञ्जयाञ्चकृमहे। परस्मैपदपक्षे भुवः अनुप्रयोगे परस्मैपदत्वमेव भवति। तुञ्जयां बभूव तुञ्जयां बभूवतुः तुञ्जयां बभूवुः तुञ्जयां बभूविथ तुञ्जयां बभूवथुः तुञ्जयां बभूव तुञ्जयां बभूव तुञ्जयां बभूविव तुञ्जयां बभूविम। असः अनुप्रयोगे तुञ्जयामास तुञ्जयामासतुः तुञ्जयामासुः तुञ्जयामासिथ तुञ्जयामासथुः तुञ्जयामास तुञ्जयामास तुञ्जयामासिव तुञ्जयामासिम। लुटि तत्र परस्मैपदपक्षे तुञ्जयिता तुञ्जयितारौ तुञ्जयितारः तुञ्जयितासि तुञ्जयितास्थः तुञ्जयितास्थ तुञ्जयितास्मि तुञ्जयितास्वः तुञ्जयितास्मः। आत्मनेपदपक्षे तुञ्जयिता तुञ्जयितारौ तुञ्जयितारः तुञ्जयितासे तुञ्जयितासाथे तुञ्जयिताध्वे तुञ्जयिताहे तुञ्जयितास्वहे तुञ्जयितास्महे। लृटि परस्मैपदपक्षे तुञ्जयिष्यति तुञ्जयिष्यतः तुञ्जयिष्यन्ति तुञ्जयिष्यसि तुञ्जयिष्यत्थः तुञ्जयिष्यथ तुञ्जयिष्यामि तुञ्जयिष्यावः तुञ्जयिष्यामः। आत्मनेपदपक्षे तुञ्जयिष्यते तुञ्जयिष्येते तुञ्जयिष्यन्ते तुञ्जयिष्यसे तुञ्जयिष्येथे तुञ्जयिष्यध्वे तुञ्जयिष्ये तुञ्जयिष्यावहे तुञ्जयिष्यामहे। लोटि परस्मैपदपक्षे तुञ्जयतु तुञ्जयतात् तुञ्जयतां तुञ्जयन्तु तुञ्जय तुञ्जयतात् तुञ्जयतं तुञ्जयत तुञ्जयानि तुञ्जयाव तुञ्जयाम। आत्मनेपदपक्षे तुञ्जयतां तुञ्जयेतां तुञ्जयन्तां तुञ्जयस्व तुञ्जयेथां तुञ्जयध्वं तुञ्जयै तुञ्जयावहै तुञ्जयामहै। लङि परस्मैपदपक्षे तत्र एवं अतुञ्जयत् अतुञ्जयताम् अतुञ्जयन् अतुञ्जयः अतुञ्जयतम् अतुञ्जयत अतुञ्जयम् अतुञ्जयाव अतुञ्जयाम इति इमानि रूपाणि भवन्ति। आत्मनेपदपक्षे अतुञ्जयत अतुञ्जयेताम् अतुञ्जयन्त अतुञ्जयथाः अतुञ्जयेथाम् अतुञ्जयध्वम् अतुञ्जये अतुञ्जयावहि अतुञ्जयामहि। विधिलिङि परस्मैपदपक्षे तुञ्जयेत् तुञ्जयेतां तुञ्जयेयुः तुञ्जयेः तुञ्जयेतं तुञ्जयेत तुञ्जयेयं तुञ्जयेव तुञ्जयेम। आत्मनेपदपक्षे तुञ्जयेत तुञ्जयेयातां तुञ्जयेरन् तुञ्जयेथाः तुञ्जयेयाथां तुञ्जयेध्वं तुञ्जयेय तुञ्जयेवहि तुञ्जयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे तुञ्जात् तुञ्जास्तां तुञ्जासुः तुञ्जाः तुञ्जास्तं तुञ्जास्त तुञ्जासं तुञ्जास्व तुञ्जास्म।
आत्मनेपदपक्षे तुञ्जयिषीष्ट तुञ्जयिषीयास्तां तुञ्जयिषीरन् तुञ्जयिषीष्ठाः तुञ्जयिषीयास्थां तुञ्जयिषीध्वं तुञ्जयीषीय तुञ्जयीषीवहि तुञ्जयीषीमहि। लङि परस्मैपदपक्षे अतुतुञ्जत् अतुतुञ्जताम् अतुतुञ्जन् अतुतुञ्जः अतुतुञ्जतम् अतुतुञ्जत अतुतुञ्जम् अतुतुञ्जाव अतुतुञ्जाम। आत्मनेपदपक्षे अतुतुञ्जता अतुतुञ्जेताम् अतुतुञ्जन्त अतुतुञ्जथाः अतुतुञ्जेथाम् अतुतुञ्जध्वम् अतुतुञ्जे अतुतुञ्जावहि अतुतुञ्जामहि। लृङि परस्मैपदपक्षे अतुञ्जयिष्यत् अतुञ्जयिष्यताम् अतुञ्जयिष्यन् अतुञ्जयिष्यः अतुञ्जयिष्यतम् अतुञ्जयिष्यत अतुञ्जयिष्यम् अतुञ्जयिष्याव अतुञ्जयिष्याम। आत्मनेपदपक्षे अतुञ्जयिष्यत अतुञ्जयिष्येताम् अतुञ्जयिष्यन्त अतुञ्जयिष्यथाः अतुञ्जयिष्येथाम् अतुञ्जयिष्यध्वम् अतुञ्जयिष्ये अतुञ्जयिष्यावहि अतुञ्जयिष्यामहि। एवञ्च णिचः अभावपक्षे तुञ्जति तुञ्जतः तुञ्जन्ति तुञ्जसि तुञ्जथः तुञ्जथः तुञ्जामि तुञ्जावः तुञ्जामः इति लट्। तुतुञ्ज तुतुञ्जतुः तुतुञ्जुः तुतुञ्जिथ तुतुञ्जथुः तुतुञ्ज तुतुञ्ज तुतुञ्जिव तुतुञ्जिम इति लिट्। तुञ्जिता तुञ्जितारु तुञ्जितारः तुञ्जितासि तुञ्जितास्थः तुञ्जितास्थ तुञ्जितास्मि तुञ्जितास्वः तुञ्जितास्मः इति लुट्। तुञ्जिष्यति तुञ्जिष्यतः तुञ्जिष्यन्ति तुञ्जिष्यसि तुञ्जिष्यथः तुञ्जिष्यथ तुञ्जिष्यामि तुञ्जिष्यावः तुञ्जिष्यामः इति लिट् लृट्। तुञ्जतु तुञ्जता तुञ्जतां तुञ्जन्तु तुञ्ज तुञ्जता तुञ्जतं तुञ्जत तुञ्जानि तुञ्जाव तुञ्जाम इति लोट्। अतुञ्जत् अतुञ्जताम् अतुञ्जन् अतुञ्जः अतुञ्जतम् अतुञ्जत अतुञ्जम् अतुञ्जाव अतुञ्जाम इति लङ्। तुञ्जेत् तुञ्जेतां तुञ्जेयुः तुञ्जेः तुञ्जेतं तुञ्जेत तुञ्जेयं तुञ्जेव तुञ्जेम इति विधिलिङ्। तुञ्जात् तुञ्जास्तं तुञ्जासुः तुञ्जाः तुञ्जास्तं तुञ्जास्त तुञ्जासं तुञ्जास्व तुञ्जास्म इति आशीर्लिङ्। अतुञ्जीत् अतुञ्जिष्टाम् अतुञ्जिषुः अतुञ्जीः अतुञ्जिष्टम् अतुञ्जिष्ट अतुञ्जिषम् अतुञ्जिष्व अतुञ्जिष्म इति तत्र लुङ्लकारः अतुञ्जिष्यत् अतुञ्जिष्यताम् अतुञ्जिष्यन् अतुञ्जिष्यः अतुञ्जिष्यतम् अतुञ्जिष्यत अतुञ्जिष्यम् अतुञ्जिष्याव अतुञ्जिष्याम इति च लृङ्लकारः भवति। पिजि इति अस्ति अग्रिमः धातुः, तस्य रूपाणि अपि कथयामः। आम्, तत्र लिटि लटि परस्मैपदपक्षे पिञ्जयति पिञ्जयतः पिञ्जयन्ति पिञ्जयसि पिञ्जयथः पिञ्जयथ पिञ्जयामि पिञ्जयावः पिञ्जयामः। आत्मनेपदपक्षे पिञ्जयते पिञ्जयेते पिञ्जयन्ते पिञ्जयसे पिञ्जयेथे पिञ्जयध्वे पिञ्जये पिञ्जयावहे पिञ्जयामहे। ततः तत्र लिट्लकारे परस्मैपदपक्षे आम् पिञ्जयाञ्चकार पिञ्जयाञ्चक्रतुः पिञ्जयाञ्चक्रुः पिञ्जयाञ्चकर्थ पिञ्जयाञ्चक्रतुः पिञ्जयाञ्चक्र पिञ्जयाञ्चकार पिञ्जयाञ्चक्र पिञ्जयाञ्चक्रुव पिञ्जयाञ्चकृम। आत्मनेपदपक्षे नैव आदौ परस्मैपदपक्षे एव वदामः भुवः असहज अनुप्रयोगे अपि। पिञ्जयां बभूव पिञ्जयां बभूवतुः पिञ्जयां बभूवुः पिञ्जयां बभूविथ पिञ्जयां बभूवथुः पिञ्जयां बभूव पिञ्जयां बभूव पिञ्जयां बभूविव पिञ्जयां बभूविम। असह अनुप्रयोगे पिञ्जयामास पिञ्जयामासतुः पिञ्जयामासुः पिञ्जयामासिथ पिञ्जयामासथुः पिञ्जयामास पिञ्जयामास पिञ्जयामासिव पिञ्जयामासिम। लुटि परस्मैपदपक्षे पिञ्जयिता पिञ्जयितारो पिञ्जयितारः पिञ्जयितासि पिञ्जयितास्थः पिञ्जयितास्थ पिञ्जयितास्मि पिञ्जयितास्वः पिञ्जयितास्मः। आत्मनेपदपक्षे पिञ्जयिता पिञ्जयितारौ पिञ्जयितारः पिञ्जयितासे पिञ्जयितासाते पिञ्जयितासाथे पिञ्जयिताध्वे पिञ्जयिताहे पिञ्जयितास्वहे पिञ्जयितास्महे। लृटि परस्मैपदपक्षे पिञ्जयिष्यति पिञ्जयिष्यतः पिञ्जयिष्यन्ति पिञ्जयिष्यसि पिञ्जयिष्यथः पिञ्जयिष्यथ पिञ्जयिष्यामि पिञ्जयिष्यावः पिञ्जयिष्यामः।
आत्मनेपदपक्षे पिञ्जयिष्यते पिञ्जयिष्येते पिञ्जयिष्यन्ते पिञ्जयिष्यसे पिञ्जयिष्येथे पिञ्जयिष्यध्वे पिञ्जयिष्ये पिञ्जयिष्यावहे पिञ्जयिष्यामहे। लोटी परस्मैपदपक्षे पिञ्जयतु पिञ्जयतात् पिञ्जयतां पिञ्जयन्तु पिञ्जय पिञ्जयतात् पिञ्जयतं पिञ्जयत पिञ्जयानि पिञ्जयाव पिञ्जयाम। आत्मनेपदपक्षे पिञ्जयतां पिञ्जयेतां पिञ्जयन्तां पिञ्जयस्व पिञ्जयेथां पिञ्जयध्वं पिञ्जयै पिञ्जयावहै पिञ्जयामहै। दृङि परस्मैपदपक्षे अपिञ्जयत् अपिञ्जयेताम् अपिञ्जयन् नैव अपिञ्जयत् अपिञ्जयत् अपिञ्जयताम् अपिञ्जयन् अपिञ्जयः अपिञ्जयतम् अपिञ्जयत अपिञ्जयम् अपिञ्जयाव अपिञ्जयाम। आत्मनेपदपक्षे अपिञ्जयत अपिञ्जयेताम् अपिञ्जयन्त अपिञ्जयथाः अपिञ्जयेथाम् अपिञ्जयध्वम् अपिञ्जये अपिञ्जयावहि अपिञ्जयामहि। विधिलिङ्गि परस्मैपदपक्षे पिञ्जयेत् पिञ्जयेया पिञ्जयेतां पिञ्जयेयुः पिञ्जयेः पिञ्जयेतं पिञ्जयेत पिञ्जयेयं पिञ्जयेव पिञ्जयेम। आत्मनेपदपक्षे पिञ्जयेत पिञ्जयेयातां पिञ्जयेरन् पिञ्जयेथाः पिञ्जयेयाथां पिञ्जयेध्वं पिञ्जयेय पिञ्जयेवहि पिञ्जयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे पिञ्जात् पिञ्जास्तां पिञ्जासुः पिञ्जाः पिञ्जास्तं पिञ्जास्त पिञ्जासं पिञ्जास्व पिञ्जास्म। आत्मनेपदपक्षे पिञ्जयीशिष्ट पिञ्जयीषीयास्तां पिञ्जयीषीरन् पिञ्जयीषीष्ठाः पिञ्जयीषीयास्तां पिञ्जयीषीध्वं पिञ्जयीषीय पिञ्जयीषीवहि पिञ्जयीषीमहि। लुङि परस्मैपदपक्षे अपिपिञ्जत् अपिपिञ्जताम् अपिपिञ्जन् अपिपिञ्जः अपिपिञ्जतम् अपिपिञ्जत अपिपिञ्जम् अपिपिञ्जाव अपिपिञ्जाम। आत्मनेपदपक्षे अपिपिञ्जत अपिपिञ्जेताम् अपिपिञ्जन्तः अपिपिञ्जथाः अपिपिञ्जेथाम् अपिपिञ्जध्वम् अपिपिञ्जे अपिपिञ्जावहि अपिपिञ्जामहि। लृङि परस्मैपदपक्षे अपिञ्जयिष्यत् अपिञ्जयिष्यताम् अपिञ्जयिष्यन् अपिञ्जयिष्यः अपिञ्जयिष्यतम् अपिञ्जयिष्यत अपिञ्जयिष्यम् अपिञ्जयिष्याव अपिञ्जयिष्याम। आत्मनेपदपक्षे अपिञ्जयिष्यत अपिञ्जयिष्येताम् अपिञ्जयिष्यन्त अपिञ्जयिष्यथाः अपिञ्जयिष्येथाम् अपिञ्जयिष्यध्वम् अपिञ्जयिष्ये अपिञ्जयिष्यावहि अपिञ्जयिष्यामहि। ततः इति तु करणं णिचः पाक्षिकत्वे लिङ्गम् इत्युक्तम्। अतः तत्र पक्षे लटि पिञ्जति पिञ्जतः पिञ्जन्ति पिञ्जसि पिञ्जथः पिञ्जथः पिञ्जामि पिञ्जावः पिञ्जामः। लिटि पिपिञ्ज पिपिञ्जतुः पिपिञ्जुः पिपिञ्जिथ पिपिञ्जत्थुः पिपिञ्ज पिपिञ्ज पिपिञ्जिव पिपिञ्जिम। लुटि पिञ्जिता पिञ्जितारौ पिञ्जितारः पिञ्जितासि पिञ्जितास्थः पिञ्जितास्थ पिञ्जितास्मि पिञ्जितास्वः पिञ्जितास्मः। लृटि पिञ्जिष्यति पिञ्जिष्यतः पिञ्जिष्यन्ति पिञ्जिष्यसि पिञ्जिष्यत्थः पिञ्जिष्यथः पिञ्जिष्यामि पिञ्जिष्यावः पिञ्जिष्यामः। लोटि पिञ्जतु पिञ्जतात् पिञ्जतां पिञ्जन्तु पिञ्ज पिञ्जतात् पिञ्जतं पिञ्जत पिञ्जानि पिञ्जाव पिञ्जाम। लङि अपिञ्जत् अपिञ्जताम् अपिञ्जन् अपिञ्जः अपिञ्जतम् अपिञ्जत अपिञ्जम् अपिञ्जाव अपिञ्जाम। विधिलिङि पिञ्जेत् पिञ्जेतां पिञ्जेयुः पिञ्जेः पिञ्जेतं पिञ्जेत पिञ्जेयं पिञ्जेव पिञ्जेम। आशीर्लिङि पिञ्जात् पिञ्जास्तां पिञ्जासुः पिञ्जाः पिञ्जास्तं पिञ्जास्त पिञ्जासं पिञ्जास्व पिञ्जास्म। लुङि अपिञ्जीत् अपिञ्जिष्टाम् अपिञ्जिषुः अपिञ्जीः अपिञ्जिष्टम् अपिञ्जिष्ट अपिञ्जिषम् अपिञ्जिष्व अपिञ्जिष्म। लृङि अपिञ्जिष्यत् अपिञ्जिष्यताम् अपिञ्जिष्यन् अपिञ्जिष्यः अपिञ्जिष्यतम् अपिञ्जिष्यत अपिञ्जिष्यम् अपिञ्जिष्याव अपिञ्जिष्याम। इति इमानि रूपाणि भवन्ति। इदित्करणात् मूले कथयति तुञ्जयति पिञ्जयति इदित्करणात् तुञ्जति पिञ्जति इति उक्तमेव। तुजपिज इति केचन इति इत्यपि अस्ति। केचन तुजपिज इत्येवमपि नाम इदित्वेन न पठन्ति केचन इति। तर्हि तुजपिज इति तुजपिज इत्येवं यदि रूपाणि स्युः तर्हि नाम तुजपिज इति धातुः यदि स्यात् तर्हि कथं रूपाणि स्युः इत्यपि अस्माभिः द्रष्टव्यं। लघुपदगुणः द्रष्टव्यः। तोजयति इत्यादीनि रूपाणि भविष्यन्ति। अस्तु, तत्र
लटि परस्मैपदपक्षे तोजयति तोजयतः तोजयन्ति तोजयसि तोजयथः तोजयथ तोजयामि तोजयावः तोजयामः एवं किल। आत्मनेपदपक्षे तोजयते तोजयेते तोजयन्ते तोजयसे तोजयेथे तोजयध्वे तोजये तोजयावहे तोजयामहे। लिटि परस्मैपदपक्षे तोजयाञ्चकार तोजयाञ्चक्रतुः तोजयाञ्चक्रुः तोजयाञ्चकर्थ तोजयाञ्चक्रतुः तोजयाञ्चक्र तोजयाञ्चकार तोजयाञ्चकर तोजयाञ्चकृव तोजयाञ्चकृम। भुवः अनुप्रयोगे तोजयां बभूव तोजयां बभूवतुः तोजयां बभूवुः तोजयां बभूविथ तोजयां बभूवथुः तोजयां बभूव तोजयां बभूव तोजयां बभूविव तोजयां बभूविम। असः अनुप्रयोगे तोजयामास तोजयामासतुः तोजयामासुः तोजयामासिथ तोजयामासथुः तोजयामास तोजयामास तोजयामासिव तोजयामासिम। आत्मनेपदपक्षे तोजयाञ्चक्रे तोजयाञ्चक्राते तोजयाञ्चक्रिरे तोजयाञ्चक्रुषे तोजयाञ्चक्राथे तोजयाञ्चक्रुड्वे तोजयाञ्चक्रे तोजयाञ्चक्रुवहे तोजयाञ्चक्रुमहे। लुटि परस्मैपदपक्षे तोजयिता तोजयितारौ तोजयितारः तोजयितासि तोजयितास्थः तोजयितास्थ तोजयितास्मि तोजयितास्वः तोजयितास्मः। लुटि आत्मनेपदपक्षे तोजयिता तोजयितारौ तोजयितारः तोजयितासे तोजयितासाथे तोजयिताध्वे तोजयिताहे तोजयितास्वहे तोजयितास्महे। ततः लृटि परस्मैपदपक्षे तोजयिष्यति तोजयिष्यतः तोजयिष्यन्ति तोजयिष्यसि तोजयिष्यथः तोजयिष्यथ तोजयिष्यामि तोजयिष्यावः तोजयिष्यामः। आत्मनेपदपक्षे तोजयिष्यते तोजयिष्येते तोजयिष्यन्ते तोजयिष्यसे तोजयिष्येथे तोजयिष्यध्वे तोजयिष्ये तोजयिष्यावहे तोजयिष्यामहे। लोटि तोजयतु तोजयतात् तोजयतां तोजयन्तु तोजय तोजयतात् तोजयतं तोजयत तोजयानि तोजयाव तोजयामः। आत्मनेपदपक्षे तोजयतां तोजयेतां तोजयन्तां तोजयस्व तोजयेथां तोजयध्वं तोजयै तोजयावहै तोजयामहै। लङि परस्मैपदपक्षे अतोजयत् अतोजयताम् अतोजयन् अतोजयः अतोजयतम् अतोजयत अतोजयम् अतोजयाव अतोजयाम। आत्मनेपदपक्षे अतोजयत अतोजयेताम् अतोजयन्त अतोजयथाः अतोजयेथाम् अतोजयध्वम् अतोजये अतोजयावहि अतोजयामहि। विधिलिङि परस्मैपदपक्षे तोजयेत् तोजयेतां तोजयेयुः तोजयेः तोजयेतं तोजयेत तोजयेयं तोजयेव तोजयेम। आत्मनेपदपक्षे तोजयेत तोजयेयातां तोजयेरन् तोजयेथाः तोजयेयाथां तोजयेध्वं तोजयेय तोजयेवहि तोजयेमहि। आशीर्लिङि परस्मैपदपक्षे तोज्यात् तोज्यास्तां तोज्यासुः तोज्याः तोज्यास्तं तोज्यास्थ तोज्यासं तोज्यास्व तोज्यास्म। आत्मनेपदपक्षे तोजयिषीष्ट तोजयिषीयास्तां तोजयिषीरन् तोजयिषीष्ठाः तोजयिषीयास्थां तोजयिषीध्वं तोजयिषीय तोजयिषीवहि तोजयिषीमहि। लुङि परस्मैपदपक्षे अतूतुजत् अतूतुजताम् अतूतुजन् अतूतुजः अतूतुजतम् अतूतुजत अतूतुजम् अतूतुजाव अतूतुजाम। आत्मनेपदपक्षे अतूतुजत अतूतुजेताम् अतूतुजन्त अतूतुजथाः अतूतुजेथाम् अतूतुजध्वम् अतूतुजे अतूतुजावहि अतूतुजामहि। लृङि परस्मैपदपक्षे अतोजयिष्यत् अतोजयिष्यताम् अतोजयिष्यन् अतोजयिष्यः अतोजयिष्यतम् अतोजयिष्यत अतोजयिष्यम् अतोजयिष्याव अतोजयिष्याम। आत्मनेपदपक्षे अतोजयिष्यत अतोजयिष्येताम् अतोजयिष्यन्त अतोजयिष्यथाः अतोजयिष्येथाम् अतोजयिष्यध्वम् अतोजयिष्ये अतोजयिष्यावहि अतोजयिष्यामहि इति इमानि रूपाणि भवन्ति। पिज् इति केचित् इत्यपि उक्तं खलु। अतः तथा चेत् रूपाणि कथं स्युः? पेजि इति भविष्यति खलु लघुपदगुणं कृत्वा। अतः पेजयति पेजयतः पेजयन्ति पेजयसि पेजयथः पेजयथ पेजयामि पेजयावः पेजयामः इति लटि परस्मैपदपक्षे। आत्मनेपदे पेजयते पेजयेते पेजयन्ते पेजयसे पेजयेथे पेजयध्वे पेजये पेजयावहे पेजयामहे। लिटि परस्मैपदपक्षे पेजयाञ्चकार पेजयाञ्चक्रतुः पेजयाञ्चक्रुः पेजयाञ्चकर्थ पेजयाञ्चक्रतुः पेजयाञ्चक्र पेजयाञ्चकार पेजयाञ्चक्र पेजयाञ्चक्रुव पेजयाञ्चक्रुम।
आत्मनेपदपक्षे नैव भुवः अनुप्रयोगे पेजयां बभूव पेजयां बभूवतुः पेजयां बभूवुः पेजयां बभूविथ पेजयां बभूवत्थुः पेजयां बभूव पेजयां बभूव पेजयां बभूविव पेजयां बभूविम असः अनुप्रयोगे पेजयामास पेजयामासतुः पेजयामासुः पेजयामासिथ पेजयामासिथ पेजयामासतुः पेजयामास पेजयामास पेजयामासिव पेजयामासिम लुटि परस्मैपदपक्षे पेजयिता पेजयितारु पेजयितारः पेजयितासि पेजयितास्थः पेजयितास्थः पेजयितास्मि पेजयितास्वः पेजयितास्मः आत्मनेपदपक्षे पेजयिता पेजयितारु पेजयितारः पेजयितासे पेजयितासाथे पेजयिताद्वे पेजयिताहे पेजयितास्वहे पेजयितास्महे लृटि परस्मैपदपक्षे पेजयिष्यति पेजयिष्यतः पेजयिष्यन्ति पेजयिष्यसि पेजयिष्यत्थः पेजयिष्यथः पेजयिष्यामि पेजयिष्यावः पेजयिष्यामः आत्मनेपदपक्षे पेजयिष्यते पेजयिष्येते पेजयिष्यन्ते पेजयिष्यसे पेजयिष्येथे पेजयिष्यद्वे पेजयिष्ये पेजयिष्यावहे पेजयिष्यामहे लोटि परस्मैपदपक्षे पेजयतु पेजयतात् पेजयतां पेजयन्तु पेजय पेजयतात् पेजयतं पेजयत पेजयानि पेजयाव पेजयाम आत्मनेपदपक्षे पेजय पेजयतां पेजयेतां पेजयन्तां पेजयस्व पेजयेथां पेजयध्वं पेजयै पेजयावहै पेजयामहै लङि परस्मैपदपक्षे अपेजयत् अपेजयताम् अपेजयन् अपेजयः अपेजयतम् अपेजयत अपेजयम् अपेजयाव अपेजयाम आत्मनेपदपक्षे अपेजयत अपेजयेताम् अपेजयन्त अपेजयथाः अपेजयेथाम् अपेजयध्वम् अपेजये अपेजयावहि अपेजयामहि ततः विधिलिङि परस्मैपदपक्षे पेजयेत् पेजयेतां पेजयेयुः पेजयेः पेजयेतं पेजयेत पेजयेयं पेजयेव पेजयेम आत्मनेपदपक्षे पेजयेत पेजयेत पेजयेयातां पेजयेरन् पेजयेथाः पेजयेयाथां पेजयेध्वं पेजयेय पेजयेवहि पेजयेमहि ततः आशीर्लिङि परस्मैपदपक्षे पेज्यात् पेज्यास्तां पेज्यासुः पेज्याः पेज्यास्तं पेज्यास्त पेज्यासं पेज्यास्व पेज्यास्म आत्मनेपदपक्षे पेजयिषीष्ट पेजयिषीयास्तां पेजयिषीरन् पेजयिषीष्ठाः पेजयिषीयास्थां पेजयिषीढ्वं पेजयिषीय पेजयिषीवहि पेजयिषीमहि लुङि परस्मैपदपक्षे अपूपुजत् अपूपुजताम् अपूपुजन् अपूपुजः अपूपुजतम् अपूपुजत अपूपुजम् अपूपुजाव अपूपुजाम आत्मनेपदपक्षे क्षन्तव्यः अपीपिजत् अपीपिजताम् अपीपिजन् अपीपिजः अपीपिजतम् अपीपिजत अपीपिजम् अपीपिजाव अपीपिजाम इति परस्मैपदपक्षे आत्मनेपदपक्षे अपीपिजत अपीपिजेताम् अपीपिजन्त अपीपिजथाः अपीपिजेथाम् अपीपिजध्वम् अपीपिजे अपीपिजावहि अपीपिजामहि लृङि परस्मैपदपक्षे अपेजयिष्यत् अपेजयिष्यताम् अपेजयिष्यन् अपेजयिष्यः अपेजयिष्यतम् अपेजयिष्यत अपेजयिष्यम् अपेजयिष्याव अपेजयिष्याम आत्मनेपदपक्षे अपेजयिष्यत अपेजयिष्येताम् अपेजयिष्यन्त अपेजयिष्यथाः अपेजयिष्येथाम् अपेजयिष्यध्वम् अपेजयिष्ये अपेजयिष्यावहि अपेजयिष्यामहि इति इमानि रूपाणि भवन्ति अग्रे कथयति मूले लजिलुजि इत्येके नाम प्रकृते हिंसाबलादाननिकेतनेषु अर्थेषु लजिलुजि इत्येवमपि केचन जनाः पठन्ति इति उभयमपि इदित्वं भजते अतः निजपक्षे आदौ रूपाणि वदामः निजभावपक्षे पश्चात् द्रक्ष्यामः इदित्वान्नं लटि परस्मैपदे लञ्जयति लञ्जयतः लञ्जयन्ति लञ्जयसि लञ्जयथः लञ्जयथ लञ्जयामि लञ्जयावः लञ्जयामः आत्मनेपदपक्षे लञ्जयते लञ्जयेते लञ्जयन्ते लञ्जयसे लञ्जयेथे लञ्जयध्वे लञ्जये लञ्जयावहे लञ्जयामहे लिटि परस्मैपदपक्षे लञ्जयाञ्चकार लञ्जयाञ्चक्रतुः लञ्जयाञ्चक्रुः लञ्जयान्
चकर्थलञ्जयान् चक्रथुः लञ्जयान् चक्रलञ्जयान् चकारलञ्जयान् चकरलञ्जयान् चक्रुवलञ्जयान् चकृम। ततः भुवः अनुप्रयोगे लञ्जयां बभूव लञ्जयां बभूवतुः लञ्जयां बभूवुः लञ्जयां बभूविथ लञ्जयां बभूवथुः लञ्जयां बभूव लञ्जयां बभूव लञ्जयां बभूविव लञ्जयां बभूविम। असः अनुप्रयोगे लञ्जयामास लञ्जयामासतुः लञ्जयामासुः लञ्जयामासिथ लञ्जयामासथुः लञ्जयामास लञ्जयामास लञ्जयामासिव लञ्जयामासिम। ततः लुटः अनुप्रयोगे लञ्जयिता लञ्जयितारौ लञ्जयितारः लञ्जयिता क्षन्तव्यः आत्मनेपदपक्षे लिटि लञ्जयान् चक्रे लञ्जयान् चक्राते लञ्जयान् चक्रिरे लञ्जयान् चक्रिषे लञ्जयान् चक्राथे लञ्जयान् चक्रिभ्वे लञ्जयान् चक्रे लञ्जयान् चक्रिवहे लञ्जयान् चक्रिमहे। ततः अग्रे लुट् लकारः भवति। परस्मैपदपक्षे लञ्जयिता लञ्जयितारौ लञ्जयितारः लञ्जयितासे लञ्जयितासाथे लञ्जयिताद्वये लञ्जयिताहे लञ्जयितास्वहे लञ्जयितास्महे। आत्मनेपदपक्षे लञ्जयिता लञ्जयितारौ लञ्जयितारः लञ्जयितासे लञ्जयितासाथे लञ्जयिताद्वये लञ्जयिताहे लञ्जयितास्वहे लञ्जयितास्महे। लृटि परस्मैपदपक्षे लञ्जयिष्यति लञ्जयिष्यतः लञ्जयिष्यन्ति लञ्जयिष्यसि लञ्जयिष्यथः लञ्जयिष्यथः लञ्जयिष्यामि लञ्जयिष्यावः लञ्जयिष्यामः। आत्मनेपदपक्षे लञ्जयिष्यते लञ्जयिष्येते लञ्जयिष्यन्ते लञ्जयिष्यसे लञ्जयिष्येथे लञ्जयिष्यद्वे लञ्जयिष्ये लञ्जयिष्यावहे लञ्जयिष्यामहे। लोटि परस्मैपदपक्षे लञ्जयतु लञ्जयतात् लञ्जयतां लञ्जयन्तु लञ्जय लञ्जयतात् लञ्जयतं लञ्जयत लञ्जयानि लञ्जयाव लञ्जयाम। आत्मनेपदपक्षे लञ्जयतां लञ्जयेतां लञ्जयन्तां लञ्जयस्व लञ्जयेतां लञ्जयध्वं लञ्जयै लञ्जयावहै लञ्जयामहै। लङि परस्मैपदपक्षे अलञ्जयत् अलञ्जयताम् अलञ्जयन् अलञ्जयः अलञ्जयतम् अलञ्जयत अलञ्जयम् अलञ्जयाव अलञ्जयाम। आत्मनेपदपक्षे अलञ्जयत अलञ्जयेताम् अलञ्जयन्त अलञ्जयथाः अलञ्जयेथाम् अलञ्जयध्वम् अलञ्जये अलञ्जयावहि अलञ्जयामहि। विधिलिङि परस्मैपदपक्षे लञ्जयेत् लञ्जयेतां लञ्जयेयुः लञ्जयेः लञ्जयेतं लञ्जयेत लञ्जयेयं लञ्जयेव लञ्जयेम। आत्मनेपदपक्षे लञ्जयेत लञ्जयेयातां लञ्जयेरन् लञ्जयेथाः लञ्जयेयाथां लञ्जयेध्वं लञ्जयेय लञ्जयेवहि लञ्जयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे लञ्ज्यात् लञ्ज्यास्तां लञ्ज्यासुः लञ्ज्याः लञ्ज्यास्तं लञ्ज्यास्त लञ्ज्यासं लञ्ज्यास्व लञ्ज्यास्म। आत्मनेपदपक्षे लञ्जयिषीष्ट लञ्जयिषीयास्तां लञ्जयिषीरन् लञ्जयिषीष्ठाः लञ्जयिषीयास्तां लञ्जयिषीढ्वं लञ्जयिषीय लञ्जयिषीवहि लञ्जयिषीमहि। लुङि परस्मैपदपक्षे अललञ्जत् अललञ्जताम् अललञ्जन् अललञ्जः अललञ्जतम् अललञ्जत अललञ्जम् अललञ्जाव अललञ्जाम। आत्मनेपदपक्षे अललञ्जत अललञ्जेताम् अललञ्जन्त अललञ्जथाः अललञ्जेथाम् अललञ्जध्वम् अललञ्जे अललञ्जावहि अललञ्जामहि। लृङि परस्मैपदपक्षे अलञ्जयिष्यत् अलञ्जयिष्यताम् अलञ्जयिष्यन् अलञ्जयिष्यः अलञ्जयिष्यतम् अलञ्जयिष्यत अलञ्जयिष्यम् अलञ्जयिष्याव अलञ्जयिष्याम। आत्मनेपदपक्षे अलञ्जयिष्यत अलञ्जयिष्येताम् अलञ्जयिष्यन्त अलञ्जयिष्यथाः अलञ्जयिष्येथाम् अलञ्जयिष्यध्वम् अलञ्जयिष्ये अलञ्जयिष्यावहि अलञ्जयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। इदित् खलु अतः इदित्वाभावपक्षे अपि रूपाणि अत्र ज्ञेयानि। लञ्जति लञ्जतः लञ्जन्ति लञ्जसि लञ्जथः लञ्जथः लञ्जामि लञ्जावः लञ्जामः इति लटि लिटि ललञ्ज ललञ्जतुः ललञ्जुः ललञ्ज ललञ्जथुः ललञ्ज नैव ललञ्जिथ ललञ्जथुः ललञ्ज ललञ्ज ललञ्जिव ललञ्जिम। लुटि लञ्जिता लञ्जितारौ लञ्जितारः लञ्जितासि लञ्जितास्थः लञ्जितास्थ लञ्जितास्मि लञ्जितास्वः लञ्जितास्मः। एवम् अग्रे लृटि लञ्जिता लञ्जिष्यति लञ्जिष्यतः लञ्जिष्यन्ति लञ्जिष्यसि लञ्जिष्यथः लञ्जिष्यथः लञ्जिष्यामि लञ्जिष्यावः लञ्जिष्यामः। लोटि
लञ्जतु लञ्जतात् लञ्जतां लञ्जन्तु लञ्जलञ्जतात् लञ्जतं लञ्जत लञ्जानि लञ्जाव लञ्जाम लङि अलञ्जत् अलञ्जताम् अलञ्जन् अलञ्जः अलञ्जतम् अलञ्जत अलञ्जम् अलञ्जाव अलञ्जाम विधिलिङि लञ्जेत् लञ्जेतां लञ्जेयुः लञ्जेः लञ्जेतं लञ्जेत लञ्जेयं लञ्जेयं लञ्जेव लञ्जेम आशिलिङि लञ्जात् लञ्जास्तं लञ्जासुः लञ्जाः लञ्जास्तं लञ्जास्त लञ्जासं लञ्जासु लञ्जास्म लुङि अलञ्जीत् अलञ्जिष्टाम् अलञ्जिषुः अलञ्जीः अलञ्जिष्टम् अलञ्जिष्ट अलञ्जिषम् अलञ्जिष्व अलञ्जिष्म लृङि अलञ्जिष्यत् अलञ्जिष्यताम् अलञ्जिष्यन् अलञ्जिष्यः अलञ्जिष्यतम् अलञ्जिष्यत अलञ्जिष्यम् अलञ्जिष्याव अलञ्जिष्याम इति मतभेदेन येषां मते लजि इति अत्र धातुः भवति तद्धातोः रूपाणि। इदानीं लुजि इत्यपि केचन कथयन्ति इत्युक्तं खलु, अतः तस्य आदौ निजः पक्षे रूपाणि कथयामः। लटि परस्मैपदे लुञ्जयति लुञ्जयतः लुञ्जयन्ति लुञ्जयसि लुञ्जयथः लुञ्जयथ लुञ्जयामि लुञ्जयावः लुञ्जयामः। आत्मनेपदपक्षे लुञ्जयते लुञ्जयेते लुञ्जयन्ते लुञ्जयसे लुञ्जयथे लुञ्जयध्वे लुञ्जये लुञ्जयावहे लुञ्जयामहे। लिटि लुञ्जयाञ्चकार लुञ्जयाञ्चक्रतुः लुञ्जयाञ्चक्रुः लुञ्जयाञ्चकर्थ लुञ्जयाञ्चक्रतुः चक्र लुञ्जयाञ्चकार लुञ्जयाञ्चकर लुञ्जयाञ्चकृव लुञ्जयाञ्चकृम। एवं खलु। भुवः अनुप्रयोगे लुञ्जयां बभूव लुञ्जयां बभूवतुः लुञ्जयां बभूवुः लुञ्जयां बभूविथ लुञ्जयां बभूवत्थुः लुञ्जयां बभूव लुञ्जयां बभूव लुञ्जयां बभूविव लुञ्जयां बभूविम। असः अनुप्रयोगे लुञ्जयामास लुञ्जयामासतुः लुञ्जयामासुः लुञ्जयामासिथ लुञ्जयामासथुः लुञ्जयामास लुञ्जयामास लुञ्जयामासिव लुञ्जयामासिम। आत्मनेपदपक्षे लुञ्जयाञ्चक्रे लुञ्जयाञ्चक्राते लुञ्जयाञ्चक्रिरे लुञ्जयाञ्चक्रिषे लुञ्जयाञ्चक्राथे लुञ्जयाञ्चक्रिड्वे लुञ्जयाञ्चक्रे लुञ्जयाञ्चक्रिवहे लुञ्जयाञ्चक्रिमहे। लुटि लुञ्जयिता लुञ्जयितारौ लुञ्जयितारः लुञ्जयितासे लुञ्जयितासि लुञ्जयितास्थः लुञ्जयितास्थ लुञ्जयितास्मि लुञ्जयितास्वः लुञ्जयितास्मः। ततः आत्मनेपदपक्षे लुञ्जयितासे लुञ्जयितासाथे लुञ्जयिता नैव लुञ्जयिता लुञ्जयितारौ लुञ्जयितारः लुञ्जयितासे लुञ्जयितासाथे लुञ्जयिताद्वे लुञ्जयिताहे लुञ्जयितास्वहे लुञ्जयितास्महे। लृटि परस्मैपदपक्षे लुञ्जयिष्यति लुञ्जयिष्यतः लुञ्जयिष्यन्ति लुञ्जयिष्यसि लुञ्जयिष्यत्थः लुञ्जयिष्यथ लुञ्जयिष्यामि लुञ्जयिष्यावः लुञ्जयिष्यामः। आत्मनेपदपक्षे लुञ्जयिष्यते लुञ्जयिष्येते लुञ्जयिष्यन्ते लुञ्जयिष्यसे लुञ्जयिष्येथे लुञ्जयिष्यध्वे लुञ्जयिष्ये लुञ्जयिष्यावहे लुञ्जयिष्यामहे। लोटि परस्मैपदपक्षे लुञ्जयतु लुञ्जयतात् लुञ्जयतां लुञ्जयन्तु लुञ्जय लुञ्जयतात् लुञ्जयतं लुञ्जयत लुञ्जयानि लुञ्जयाव लुञ्जयाम। आत्मनेपदपक्षे लुञ्जयतां लुञ्जयेतां लुञ्जयन्तां लुञ्जयस्व लुञ्जयेथां लुञ्जयध्वं लुञ्जयै लुञ्जयावहै लुञ्जयामहै। लङि परस्मैपदपक्षे अलुञ्जयत् अलुञ्जयत् अलुञ्जयताम् अलुञ्जयन् अलुञ्जयः अलुञ्जयतम् अलुञ्जयत अलुञ्जयम् अलुञ्जयाव अलुञ्जयाम। आत्मनेपदपक्षे अलुञ्जयत अलुञ्जयेताम् अलुञ्जयन्त अलुञ्जयथाः अलुञ्जयेथाम् अलुञ्जयध्वम् अलुञ्जये अलुञ्जयावहि अलुञ्जयामहि। विधिलिङि परस्मैपदपक्षे लुञ्जयेत् लुञ्जयेतां लुञ्जयेयुः लुञ्जयेः लुञ्जयेतं लुञ्जयेत लुञ्जयेयं लुञ्जयेव लुञ्जयेम। आत्मनेपदपक्षे लुञ्जयेत लुञ्जयेयातां लुञ्जयेरन् लुञ्जयेथाः लुञ्जयेयाथां लुञ्जयेध्वं लुञ्जयेय लुञ्जयेवहि लुञ्जयेमहि। आशीलिङि परस्मैपदपक्षे लुञ्ज्यात् लुञ्ज्यास्तां लुञ्ज्यासुः लुञ्ज्याः लुञ्ज्यास्तं लुञ्ज्यास्त लुञ्ज्यासं लुञ्ज्यास्व लुञ्ज्यास्म। आत्मनेपदपक्षे लुञ्जयिष्यीष्ठ लुञ्जयिष्यीयास्तां लुञ्जयिष्यीरन् लुञ्जयिष्यीष्ठाः लुञ्जयिष्यीयास्तां लुञ्जयिष्यीढ्वं लुञ्जयिष्यीय लुञ्जयिष्यीवहि लुञ्जयिष्यीमहि। लुङि परस्मैपदपक्षे अलुलुञ्जत् अलुलुञ्जताम् अलुलुञ्जन् अलुलुञ्जः अलुलुञ्जतम् अलुलुञ्जत अलुलुञ्जम् अलुलुञ्जाव अलुलुञ्जाम। आत्मनेपदपक्षे अलुलुञ्जत अलुलुञ्जेताम् अलुलुञ्जन्त अलुलुञ्जथाः अलुलुञ्जेथाम् अलुलुञ्जद्
पेसयध्वम् अलुलुञ्जे अलुलुञ्जावहि अलुलुञ्जामहि लृङि परस्मैपदपक्षे अलुञ्जिष्यत् अलुञ्जिष्यताम् अलुञ्जिष्यन् अलुञ्जिष्यः अलुञ्जिष्यतम् अलुञ्जिष्यत अलुञ्जिष्यम् अलुञ्जिष्याव अलुञ्जिष्याम आत्मनेपदपक्षे अलुञ्जिष्यता अलुञ्जिष्येताम् अलुञ्जिष्यन्त अलुञ्जिष्यथाः अलुञ्जिष्येथाम् अलुञ्जिष्यध्वम् अलुञ्जिष्ये अलुञ्जिष्यावहि अलुञ्जिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। एवञ्च मतभेदेन सर्वेपि अत्र धातवः दृष्टाः। इदानीम् अग्रिमं धातुं वयं पश्यामः। अग्रे धातुः भवति पीसागतौ इति गत्यर्थकः भवति। तत्र मूले कथयति पेसयति पेसति इति तु शपि गतं नाम शपि पेसति इति पूर्वम् अस्माभिः पठितम् अस्ति। एवं खलु। अतः पिस इत्यस्य रूपाणि वदामः। लघुपदगुणः अत्र द्रष्टव्यः। लटि परस्मैपदपक्षे पेसयति पेसयतः पेसयन्ति पेसयसि पेसयथः पेसयथः पेसयामि पेसयावः पेसयामः। आत्मनेपदपक्षे पेसयते पेसयेते पेसयन्ते पेसयसे पेसयेथे पेसयध्वे पेसये पेसयावहे पेसयामहे। ततः लिटि परस्मैपदपक्षे पेसयाञ्चकार पेसयाञ्चक्रतुः पेसयाञ्चक्रुः पेसयाञ्चकर्थ पेसयाञ्चक्रथुः पेसयाञ्चक्र पेसयाञ्चकार पेसयाञ्चकर पेसयाञ्चकृव पेसयाञ्चकृम। भुवः अनुप्रयोगे पेसयां बभूव पेसयां बभूवतुः पेसयां बभूवुः। मध्यमपुरुषे पेसयां बभूविथ पेसयां बभूवथुः पेसयां बभूव पेसयां बभूव पेसयां बभूविव पेसयां बभूविम। असः अनुप्रयोगे पेसयामास पेसयामासतुः पेसयामासुः पेसयामासिथ पेसयामासथुः पेसयामास पेसयामास पेसयामासिव पेसयामासिम। एवं खलु। आत्मनेपदपक्षे पेसयाञ्चक्रे पेसयाञ्चक्राते पेसयाञ्चक्रिरे पेसयाञ्चकृषे पेसयाञ्चक्राथे पेसयाञ्चकृड्वे पेसयाञ्चक्रे पेसयाञ्चकृवहे पेसयाञ्चकृमहे। तदनन्तरं लुटि परस्मैपदपक्षे पेसयिता पेसयितारौ पेसयितारः पेसयितासे पेसयितासाथे पेसयिताद्भे पेसयिताहे पेसयितास्वहे पेसयितास्महे। आत्मनेपदपक्षे पेसयिता पेसयितारौ पेसयितारः पेसयितासे पेसयितासाथे पेसयिताद्भे पेसयिताहे पेसयितास्वहे पेसयितास्महे। रेडि। तत्र पेसयिष्यति पेसयिष्यतः पेसयिष्यन्ति पेसयिष्यसि पेसयिष्यथः पेसयिष्यथ पेसयिष्यामि पेसयिष्यावः पेसयिष्यामः। आत्मनेपदपक्षे पेसयिष्यते पेसयिष्यते पेसयिष्यन्ते पेसयिष्यसे पेसयिष्यथे पेसयिष्येथे पेसयिष्यध्वे पेसयिष्ये पेसयिष्यावहे पेसयिष्यामहे। लोटि परस्मैपदपक्षे पेसयतु पेसयतात पेसयतां पेसयतां पेसयन्तु पेसय पेसयतात पेसयतां पेसयतं पेसयत पेसयानि पेसयाव पेसयाम। आत्मनेपदपक्षे पेसयतां पेसयेतां पेसयन्तां पेसयस्व पेसयेथां पेसयध्वं पेसयै पेसयावहै पेसयामहै। लङि परस्मैपदपक्षे अपेसयत् अपेसयताम् अपेसयन् अपेसयः अपेसयतम् अपेसयत अपेसयम् अपेसयाव अपेसयाम। आत्मनेपदपक्षे अपेसयत अपेसयेताम् अपेसयन्त अपेसयथाः अपेसयेथाम् अपेसयध्वम् अपेसयेय अपेसयेवहि अपेसयेमहि। एवं खलु। इति लङ्लकारे विधिलिङ्गकारे परस्मैपदपक्षे पेसयेत् पेसयेतां पेसयेयुः पेसयेः पेसयेतं पेसयेत पेसयेयं पेसयेव पेसयेम। आत्मनेपदपक्षे पेसयेत पेसयेयातां पेसयेरन् पेसयेथाः पेसयेयाथां पेसयेध्वं पेसयेय पेसयेवहि पेसयेमहि।
आशीर्लिङ्गि परस्मैपदपक्षे पेस्यात् पेस्यास्तां पेस्यासुः पेस्याः पेस्यास्तं पेस्यास्त पेस्यासं पेस्यास्व पेस्यास्म। आत्मनेपदपक्षे पेसयिषीष्ट पेसयिषीयास्तां पेसयिषीरन् पेसयिषीष्ठाः पेसयिषीयास्तां पेसयिषीढ्वं पेसयिषीय पेसयिषीवहि पेसयिषीमहि। एवं खलु। लुङि परस्मैपदपक्षे अपीपिसत् अपीपिसताम् अपीपिसन् अपीपिसः अपीपिसताम् अपीपिसत अपीपिसम् अपीपिसाव अपीपिसाम। आत्मनेपदपक्षे अपीपिसत अपीपिसताम् अपीपिसन्त अपीपिसत्थाः अपीपिसेथाम् अपीपिसद्भुम् अपीपिसे अपीपिसावहि अपीपिसामहि इति लुङि रूपाणि। लृङि परस्मैपदपक्षे अपेसयिष्यत् अपेसयिष्यताम् अपेसयिष्यन् अपेसयिष्यः अपेसयिष्यतम् अपेसयिष्यत अपेसयिष्यम् अपेसयिष्याव अपेसयिष्यामः। आत्मनेपदपक्षे अपेसयिष्यत अपेसयिष्येताम् अपेसयिष्यन्त अपेसयिष्यथाः अपेसयिष्येथाम् अपेसयिष्यध्वम् अपेसयिष्ये अपेसयिष्यावहि अपेसयिष्यामहि इति इमानि रूपाणि भवन्ति। पिसधातुः यः भवादिकः वर्तते तस्य तु पेसति इति रूपाणि भवेयुः इति। प्रकृते तु निजन्तत्वेनैव रूपाणि अस्माभिः वक्तव्यानि भवेयुः इत्यपि अस्ति। समीचीनम्। अधुना अग्रिमं धातुं पश्यामः। शान्त्वसामप्रयोगे इत्यस्ति अग्रिमः धातुः। अस्य रूपाणि पश्यामः। तत्र मूले रूपाणि न दत्तानि, वयं कथयामः। शोपदेशः धात्वादेशः सः इति स्मर्तव्यं। तत्र लटि परस्मैपदे सान्त्वयति सान्त्वयतः सान्त्वयतः सान्त्वयन्ति सान्त्वयसि सान्त्वयथः सान्त्वयथ सान्त्वयामि सान्त्वयावः सान्त्वयामः। आत्मनेपदपक्षे सान्त्वयते सान्त्वयेते सान्त्वयन्ते सान्त्वयसे सान्त्वयेथे सान्त्वयध्वे सान्त्वये सान्त्वयावहे सान्त्वयामहे। लिटि परस्मैपदपक्षे सान्त्वयाञ्चकार सान्त्वयाञ्चक्रतुः सान्त्वयाञ्चक्रुः सान्त्वयाञ्चकर्थ सान्त्वयाञ्चक्रतुः सान्त्वयाञ्चक्र सान्त्वयाञ्चकार सान्त्वयाञ्चकृव सान्त्वयाञ्चकृम। एवं खलु। भुवः अनुप्रयोगः सान्त्वयां बभूव सान्त्वयां बभूवतुः सान्त्वयां बभूवुः सान्त्वयां बभूविथ सान्त्वयां बभूवथुः सान्त्वयां बभूव सान्त्वयां बभूव सान्त्वयां बभूविव सान्त्वयां बभूविम। असः अनुप्रयोगे सान्त्वयामास सान्त्वयामासतुः सान्त्वयामासुः सान्त्वयामासिथ सान्त्वयामासथुः सान्त्वयामास सान्त्वयामास सान्त्वयामासिव सान्त्वयामासिम। लुटि परस्मैपदपक्षे नैव लिटि आत्मनेपदपक्षे सान्त्वयाञ्चकार सान्त्वयाञ्चक्रे सान्त्वयाञ्चक्राते सान्त्वयाञ्चक्रिरे सान्त्वयाञ्चकृषे सान्त्वयाञ्चक्राथे सान्त्वयाञ्चकृढ्वे सान्त्वयाञ्चक्रे सान्त्वयाञ्चकृवहे सान्त्वयाञ्चकृमहे। लुटि परस्मैपदपक्षे सान्त्वयिता सान्त्वयितारौ सान्त्वयितारः सान्त्वयितासि सान्त्वयितास्थः सान्त्वयितास्थः सान्त्वयितास्मि सान्त्वयितास्वः सान्त्वयितास्मः। आत्मनेपदपक्षे सान्त्वयिता सान्त्वयितारौ सान्त्वयितारः सान्त्वयितासे सान्त्वयितासाथे सान्त्वयिताध्वे सान्त्वयिताहे सान्त्वयितास्वहे सान्त्वयितास्महे। लृटि परस्मैपदपक्षे एवं सान्त्वयिष्यति सान्त्वयिष्यतः सान्त्वयिष्यन्ति सान्त्वयिष्यसि सान्त्वयिष्यथः सान्त्वयिष्यथ सान्त्वयिष्यामि सान्त्वयिष्यावः सान्त्वयिष्यामः। आत्मनेपदपक्षे सान्त्वयिष्यते सान्त्वयिष्येते सान्त्वयिष्यन्ते सान्त्वयिष्यसे सान्त्वयिष्येथे सान्त्वयिष्यध्वे
सान्त्वयिष्ये सान्त्वयिष्यावहे सान्त्वयिष्यामहे। लोटी परस्मैपदपक्षे सान्त्वयतु सान्त्वयतात् सान्त्वयतां सान्त्वयन्तु सान्त्वय सान्त्वयतात् सान्त्वयतं सान्त्वयत सान्त्वयानि सान्त्वयाव सान्त्वयाम। आत्मनेपदपक्षे सान्त्वयतां सान्त्वयेतां सान्त्वयन्तां सान्त्वयस्व सान्त्वयेथां सान्त्वयध्वं सान्त्वयै सान्त्वयावहै सान्त्वयामहै। ततः लङि परस्मैपदपक्षे असान्त्वयत् असान्त्वयताम् असान्त्वयन् असान्त्वयः असान्त्वयतम् असान्त्वयत असान्त्वयम् असान्त्वयाव असान्त्वयाम। आत्मनेपदपक्षे असान्त्वयत असान्त्वयेताम् असान्त्वयन्त असान्त्वयथाः असान्त्वयेथाम् असान्त्वयध्वम् असान्त्वये असान्त्वयावहि असान्त्वयामहि। विधिलिङ्गि परस्मैपदपक्षे सान्त्वयेत् सान्त्वयेतां सान्त्वयेयुः सान्त्वयेः सान्त्वयेतं सान्त्वयेत सान्त्वयेयं सान्त्वयेव सान्त्वयेम। आत्मनेपदपक्षे सान्त्वयेत सान्त्वयेयातां सान्त्वयेरन् सान्त्वयेथाः सान्त्वयेथां सान्त्वयेध्वं सान्त्वयेय सान्त्वयेवहि सान्त्वयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे सान्त्व्यात् सान्त्व्यास्तां सान्त्व्यासुः सान्त्व्याः सान्त्व्यास्तं सान्त्व्यास्व नैव सान्त्व्यात् सान्त्व्यास्तां सान्त्व्यासुः सान्त्व्याः सान्त्व्यास्तं सान्त्व्यास्व सान्त्व्यासं सान्त्व्यास्व सान्त्व्यास्म। आत्मनेपदपक्षे सान्त्वयीशीष्ट सान्त्वयीषीयास्तां सान्त्वयीषीरन् सान्त्वयीषीष्ठाः सान्त्वयीषीयास्तां सान्त्वयीषीध्वं सान्त्वयीषीय सान्त्वयीषीवहि सान्त्वयीषीमहि। लङि परस्मैपदपक्षे अससान्त्वत् क्षन्तव्य लुङि परस्मैपदे अससान्त्वत् अससान्त्वताम् अससान्त्वन् अससान्त्वः अससान्त्वतम् अससान्त्वत अससान्त्वम् अससान्त्वाव अससान्त्वाम। आत्मनेपदपक्षे अससान्त्वत अससान्त्वेताम् अससान्त्वन्त अससान्त्वथाः अससान्त्वेथाम् अससान्त्वध्वम् अससान्त्वे अससान्त्वावहि अससान्त्वामहि। लृङि परस्मैपदपक्षे असान्त्वयिष्यत् असान्त्वयिष्ये असान्त्वयिष्यताम् असान्त्वयिष्यन् असान्त्वयिष्यः असान्त्वयिष्यताम् मध्यमपुरुषे पुनः वदामि असान्त्वयिष्यः असान्त्वयिष्यतम् असान्त्वयिष्यत असान्त्वयिष्यम् असान्त्वयिष्याव असान्त्वयिष्याम। आत्मनेपदपक्षे असान्त्वयिष्यत असान्त्वयिष्येताम् असान्त्वयिष्यन्त असान्त्वयिष्यथाः असान्त्वयिष्येथाम् असान्त्वयिष्यध्वम् असान्त्वयिष्ये असान्त्वयिष्यावहि असान्त्वयिष्यामहि इति इमानि रूपाणि भवन्ति। एवं खलु। ततः अग्रे अग्रिमः धातुः द्रष्टव्यः। सामप्रयोगार्थे एषः विशिष्टः धातुः वस्तुतः अस्माभिः दृष्टः। एवं खलु। अग्रे भवति श्वल्क वल्क परिभाषणे इति धातुद्वयमस्ति अग्रे। तदनन्तरं ष्णिः स्फिट इत्यादयः अन्येपि धातवः वर्तन्ते।
अस्तु, श्वल्क इति धातोः आरभ्य सर्वाणि रूपाणि वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंहृतः भवति। व्याख्यायां तत्र या कापि पङ्क्तिः अद्य न पठिता अस्माभिः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः सप्तमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।